अस्मद्गुरुभ्यो नमः। पादुके यतिराजस्य कथयन्ति यदाख्यया तस्य दाशरथे पादौ शिरसा धारयाम्यहम्। यश्चक्रे भक्तनगरे धाटी पञ्चकमुत्तमम् रामानुजाय साक्षात्तम् वन्दे दाशरथिं गुरुम्। पाषण्डद्रुमषण्डदावदहनः चार्वाकशैलासनिः बौद्धध्वान्तनिरासवासरपतिः जैनेव कण्ठीरवः मायावादिभुजङ्गभङ्गगरुडः त्रैविध्यचूडामणिः श्रीरङ्गे स जयध्वजो विजयते रामानुजोऽयं मुनिः। पाषण्डषण्डगिरिखण्डनवज्रदण्डाः प्रच्छन्नबौद्धमकरालयमन्तदण्डाः वेदान्तसारसुखदर्शनदीपदण्डाः रामानुजस्य विलसन्ति मुने श्रीदण्डाः। चारित्रोद्धारदण्डम् चतुर्नयपथानं क्रियाकेतुदण्डम् सद्विद्यादीपदण्डम् सकलकलिकथा संहते कालदण्डम् त्रय्यन्तालम्बदण्डम् त्रिभुवनविजयक्षत्रसौवर्णदण्डम् भक्ते रामानुजार्यः प्रतिगतशिरो वज्रदण्डम् श्रीदण्डम् त्रय्यामाङ्गल्यसूत्रम् त्रियुगयुगपदारोहणालम्बसूत्रम् सद्विद्यादीपसूत्रम् सकलकलिकथा संहते कालसूत्रम् प्रज्ञासूत्रम् बुधानाम् रसमदनमनः पद्मिनीनादसूत्रम् रक्षासूत्रम् मुनीनाम् जयति यतिपते वक्षसि ब्रह्मसूत्रम् पाषण्डसागरमहाबलवामुखाग्निः श्रीरङ्गराजचरणाम्बुजमूलदासः श्रीविष्णुलोकमणिमण्डपमार्गधारी रामानुजो विजयते यतिराजराजेश्वरी।